श्रीहरिनाममाला मन्त्रस्तोत्रम्। गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभं गोवर्धनोद्धरं धीरं तं वन्दे गोमतीप्रियम्। नारायणं निराकारं नरवीरं नरोत्तमं नृसिंहनागनाथं च तं वन्दे नरकान्तकम्। पीताम्बरं पद्मनाभं पद्माक्षं पुरुषोत्तमं पवित्रं परमानन्दं तं वन्दे परमेश्वरम्। राघवं रामचन्द्रं च रावणारिं रमापतिं राजीवलोचनं रामं तं वन्दे रघुनन्दनम्। वामनं विश्वरूपं च वासुदेवं च विठ्ठलं विश्वेश्वरं विभुं व्यासं तं वन्दे देवकीसुतं। दामोदरं दिव्यसिंहं दयालुं दीननायकं दैत्यारिं देवदेवेशं तं वन्दे देवकीसुतम्। मुरारिं माधवं मत्स्यं मुकुन्दं मुष्टिमर्दनं मुञ्जकेशं महाबाहु तं वन्दे मधुसूदनम्। केशवं कमलाकान्तं कामेशं कौस्तुभप्रियं कौमोदरीधरं कृष्णं तं वन्दे गौरवान्तकम्। भूधरं भुवनानन्दं भूतेशं भूतनायकं भावनैकं भुजङ्गेशं तं वन्दे भावनाशनम्। जनार्दनं जगन्नाथं जगच्चाड्यविनाशकं जामदग्निं वरं ज्योतिस्तं वन्दे जलशायिनम्। चतुर्भुजं चिदानन्दं चाणूरमल्लमर्दनं चराचरगतं देवं तं वन्दे चक्रपाणिनम्। श्रियःकरं श्रियोनाथं श्रीधरं श्रीवरप्रदं श्रीवत्सलधरं सौम्यं तं वन्दे श्रीसुरेश्वरम्। योगीश्वरं यज्ञपतिं यशोदानन्ददायकं यमुनाजलकल्लोलं तं वन्दे यदुनायकम्। शालिग्रामशिलाशुद्धं शङ्खचक्रोपशोभितं सुरासुरमसदासेव्यं तं वन्दे साधुवल्लभम्। त्रिविक्रमं तमोमूर्तिं त्रिविधाघौघनाशनं त्रिस्थलं तीर्थराजेन्द्रं तं वन्दे तुलसीप्रियम्। अनन्तवादिपुरुषमच्युतं वरप्रदम् आनन्दं च सदानन्दं तं वन्दे चाघनाशनम्। लीलयाधृतभूभारं लोकसत्त्वैकवन्दितं लोकेश्वरं च श्रीकान्तं तं वन्दे लक्ष्मणप्रियम्। हरिं च हरिणाक्षं च हरिनाथं हरिप्रियं हलायुधसंहायं च तं वन्दे हनुमत्मतिम्। हरिनामकृतामाला पवित्रा पापनाशिनी बलिराजेन्द्रेण चोक्ता कण्ठे धार्या प्रयत्नतः इति बलिराजेन्द्रेणोक्तं हरिनाममाला स्तोत्रं सम्पूर्णम्।